छोटी आरती हो आरती के बाद, बाद दर्शन कतार शुरू होगी श्री सचिदानंद सदरा साईनाथ महाराज के जय हरी ओम नम शंभवाय च मयो भवाय च नम शराय च मयस्कराय च नम शिवाय शिवतराय चमं देवा असपत्न सुवधव महदे क्षत्रा महते जैष्ठा महते जाये दसेंद्रिया मोख्य बुद्ध म मुख्य ुत रमस खवोमी राज शोभस्माक ब्राह्मणाग्नुराज श्वेतांग श्वेत वस्त्र सितकुसुमगन पूजित श्वेतंध क्षीरादौर दीप रत्न गौरभुः पाशाङ्कुशाब्जाभयवरदघृतम् चन्द्रमौलिन्द्रिनेत्रम् ध्यायेच्छान्त्यरथमीशम् गणपतिममलम् श्रीसमेतम् प्रसन्नम् गुरुरब्रह्मा गुरुरविष्णु गुरुरदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः स्वद्गुरुः सायिनाथ देवताभ्यो नमः प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य वनस्पतिरसोद्भूतो गण्हाढ्यो गन्धौत्तमः आग्रेयः सर्वदेवानाम् धूपोऽयम् प्रतिगृह्यताम् धूपमाघ्रापयामि साजवर्ति संयुक्तम् वन्निना योजितम् मया दीपम् गृहाण देवेश त्रैलोक्यतिविरापः दीपम् दर्शयामि दीपानान्तरेण नैवेद्यम् निवेदयामि चतुष्कोणमण्डलम् कृत्वा तदुपरि नैवेद्यपात्रम् निधाय गायत्रीमन्त्रेण पात्रम् प्रोक्षयेत् वरदेन वर्गिञ्जामि धेनुमुद्रयामृतीकृत्य ग्रासमुद्रया ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः नैवेद्य मध्ये समर्पयामि पुनर्नैवेद्यम् निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः नैवेद्यं समर्पयामि हस्तप्रक्षालनम् समर्पयामि मुखप्रक्षालनम् समर्पयामि करोद्वर्तनार्थे चन्दनं समर्पयामि तथा च मङ्गलारार्धिकदीपम् दर्शयामि शिर्डि माझे साई बाबार मावर बाबार मावर बाबार मावर शुद्ध भक्ति चन्द्र भागा भावपुण्डली गागा पुण्डली गजागा भाव पुण्डली गजागा याहयाहो अवयजन गुरुबाबा शिवन्दन सायन् शिवन्दन गुरुबाबा शिवन्दन गडु मड बाबा साई भाव आई पाव माझे आई भाव पाव माझे आई श्री सचिदानंद सदगुरु साईनाथ महाराज की जय